प्राणादीन् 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 सन्नियम्य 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 प्रणिहित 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 मनसां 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 योगिनां योगिनां योगिनाम् अन्तरङ्गे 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 तुङ्गं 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 सङ्कोच्य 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 रूपं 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 विरचित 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 दहर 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 आकाश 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 कृच्छ्रासिकेन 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 प्राप्तं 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 यत् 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 पूरुषेण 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 स्वमहिम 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 सदृशं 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 धाम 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 कामप्रदं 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 वह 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 भूयात् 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 तत् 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 भूः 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 भुवः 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 स्वः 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 त्रय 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 वरिवसितं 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 पुष्कराक्ष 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 आयुध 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 अक्षं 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 प्राणादीन् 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 सन्नियम्य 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 प्रणिहितमनसां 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 योगिनामन्तरङ्गे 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 तुङ्गं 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 सङ्कोच्य रूपं सङ्कोच्य रूपं सङ्कोच्य रूपं विरचित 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 दहराकाश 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 कृच्छ्रासिकेन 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 प्राप्तं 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 यत्पूरुषेण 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 स्वमहिम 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 सदृशं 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 धाम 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 कामप्रदं वः कामप्रदं वः कामप्रदं वः भूयात् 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 तत् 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 भूयात्तत् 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 भूः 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 भूयात्तद्भूः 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 भुवः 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 भूयात्तद्भूर्भुवः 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 स्वः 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 भूयात्तद्भूर्भुवस्वः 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 त्वय त्रय त्रय परिवसितं वरिवसितं वरिवसितं पुष्कराक्षायुधाक्षं। पुष्कराक्षायुधाक्षं पुष्कराक्षायुधाक्षं। प्राणादीन् सन्नियम्य प्रणिहितमनसां योगिनामन्तरङ्गे। प्राणादीन् सन्नियम्य प्रणिहितमनसां योगिनामन्तरङ्गे। प्राणादीन् सन्नियम्य प्रणिहितमनसां योगिनामन्तरङ्गे। तुङ्गं सङ्कोच्य रूपं विरचितदहराकाशकृच्छ्रासिकेन। तुङ्गं सङ्कोच्य रूपं विरचितदहराकाशकृच्छ्रासिकेन। तुङ्गं सङ्कोच्य रूपं विरचितदहराकाशकृच्छ्रासिकेन। प्राप्तं यत्पूरुषेण स्वमहिमसदृशं धाम कामप्रदं वः। प्राप्तं यत्पूरुषेण स्वमहिमसदृशं धाम कामप्रदं वः। प्राप्तं यत्पूरुषेण स्वमहिमसदृशं धाम कामप्रदं वः। भूयात्तद्भूर्भुवस्वः त्वयवरिवसितं पुष्कराक्षायुधाक्षम्। भूयात्तद्भूर्भुवस्वः त्रयवरवसितं पुष्कराक्षायुधाक्षम्। भूयात्तद्भूर्भुवस्वः त्रयवरिवसितं पुष्कराक्षायुधाक्षम्। प्राणादीन् सन्नियम्य प्रणिहितमनसां योगिनामन्तरङ्गे। तुङ्गं सङ्कोच्य रूपं विरचितदहराकाशकृच्छ्रासिकेन। प्राप्तं यत्पूरुषेण स्वमहिमसदृशं धाम कामप्रदं वः। भूयात्तद्भूर्भुवस्वः त्वयवरिवसितं पुष्कराक्षायुधाक्षम्।